प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायण प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्यागुप्रावसवः सर्वाणि सच्छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्तश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यश्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यक्रियव्याहरेत् न वैति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् न वैति द्वेऽक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याक्षरं पदम् यो ह वै नारायणस्याक्षरं पदमप्येति अनपद्रुवः सर्वमायुरेति विन्दते प्राजापत्यं राजस्वोषं कौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति यो एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारो मकार इति तानेकदा समभरत्तदेतदोमिति यमुक्त्वामुच्यते योगी जन्मसंसारबन्धनात् विमुक्तो नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मादातिराहं मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकारणं परब्रह्मो एतदर्थर्वशिरो योगीते रातरदीयानो रात्रिकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापो भवति सायमदीयानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्याभिमुखो दीयानः पञ्चमादित्योपागतः प्रमुच्यते सर्वदेवानारायणपुण्यं नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हे देवदेवोत्तम निर्वदा सार्वभौम पुराणपुरुषोत्तम अखिलाण्डकोटि ब्रह्माण्ड नायक श्री भूनीला समेत श्री वेंकटेश्वर स्वामिनः परिपूर्ण कृपा कटाक्षेन स्वामिनः प्रीत्यर्थो सप्तदश वार्षिक ब्रह्मोत्सवाख्य कर्मणः कर्माणङ्गत्वं वेद पुराण इतिहास दिव्य प्रबंधान अवधारय तेषु प्रथमतः ऋग्वेद प्रिय ऋग्वेदमवधारय हर्यप्पाळ् ऋग्वेदम् ओम श्री गुरुभ्यो नमः हरिः ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रावस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती
सिद्धीनामवित्रियवतो ॐ अग्निमीळे पुरोहितं यज्ञस्यादेव मृत्युजम् होतारं रत्नधातामम् अग्निः पूर्वे भृषिभिरीढ्यो नोदानैरुदा स देवान् एह वक्षति अग्निना रयिमश्नवत्पोषामेव दिवे दीपे यशसं वीरवर्तमम् अग्नेयं यज्ञमध्वरं विप्रदः परिभोरसि स यद्देवेषु गच्छति अग्निर्होता कवित्रातः सत्यचित्रश्रावस्तमम् देवो देवेभिरागामतो हरिः ओं स्वस्ति यजुर्वेदप्रिया यजुर्वेदमवधारय श्रियपाळ यजुर्वेदम् ॐ इषेत्त्वा वायवस्थो वायवस्थो देवो वस्सविता प्रार्थयतो ततः अधर्वणवेदप्रिया अधर्वणवेदमवधारय ॐ अग्ननायाय वीतये गृणानोऽप्यदादये न्योदासत्सि बर्हिषि हरिः ॐ स्वस्ति सामवेदप्रिया सामवेदमवधारय ॐ शन्नो देवीर्विष्णाय आपो भवन्तु वीतये तयोर्विश्रावन्तु नः हरिः ॐ स्वस्ति विष्णुसहस्रनाम प्रिय विष्णुसहस्रनामवधारय हर्यप्पाळ् विष्णुसहस्रनामस्तोत्रम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः हरिः ॐ स्वस्ति श्री सुदर्शन स्वामिनः प्रियार्थं सुदर्शन शतकमवधारय हर्यप्पाळ् श्री सुदर्शन शतकम् रङ्गेश विज्ञप्तिकरामयस्य चकार चक्रेश रुचिं निवृत्तये समाश्रयेऽहं वरपूरणीं यः तं पुरनारायणनामकं मुनिम् सौदर्शन् युज्जिहाना दिशि विदिशि तिरस्कृत्य सावित्यमर्चिः बाह्या बाह्यान्धकारक्षतजगदलङ्कारभूम्ना स्वधाम्ना दोःखर्जो दूरगर्जद्विपदरिपुवधो कण्ठवैकल्यकल्या ज्वाला जाज्वल्यमाना विदर्द भवतां वीप्सया वीप्सितानि हरिः ॐ श्रीमद्भगवद्गीतप्रिया श्रीमद्भगवद्गीतमवधारय धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय हरिः ॐ श्रीमद् रामायणमवधारय हर्यप्पाळ् श्रीमद् रामायणम् तपस्वाध्याय निरतं तपस्वी वाक्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् तपस्वाध्याय निरतं तपस्वी वाक्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् हरिः ॐ श्रीमद्दिव्यप्रबन्धप्रिय दिव्यप्रबन्धमवधारय हर्यप्पाळ् दिव्यप्रबन्धं श्रीशैलेशदयापात्रं दीभत्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्ययामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् जय श्रीमन्नारायण ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. స్వామి ఈ పంచపాటి తీసుకోండి బయటికి